नमो वाचे या चोदिता या चानुदिता तस्यै वाचे नमो नमो वाचे। नमो वाचस्पतये नमऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मा ऋषयो मन्त्रकृतो मन्त्रपतयः परादुर्माः ऋषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवीं वाचमुद्यासगुं शिवामदस्तां जुष्टां देवेभ्यः शर्म मेद्यौः शर्म पृथिवी शर्म विश्वमिदं जगत्। शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति। भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये। तस्मा अहमिदमुपस्तरणमुपस्त्रिण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहासिष्टं मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीन् देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु। ॐ शान्ति शान्ति शान्तिः।